श्री सरस्वत्यै नमः। श्री गुरुभ्यो नमः। एतावता अस्माभिः सन्धिप्रकरणस्य यणसन्धि, गुणसन्धि, वृद्धिसन्धि, अयादि आदेशसन्धि, लोपसन्धि, पररूपसन्धि, पूर्वरूपसन्धि इत्यादिकं सर्वं पठितम्। अधुना प्रकृतिभावः इति विशिष्टः सन्धिप्रकारः अस्ति। तं सन्धिप्रकारम् अधुना पश्यामः। तस्मात् अपि प्राक् तत्र सन्ति कानिचन सूत्राणि, तेषां विचारः अवश्यतया कर्तव्यो भवति आदेश आगम विषये। तद्विषये किञ्चित् बोधयामि, ततः परं साक्षात् सूत्रार्थं प्रति अथवा सूत्रं प्रति गच्छामः। स्लैड् दृश्यते खलु? अधुना प्रकृतिभावः इति प्रकरणम् आरप्स्यते। प्रकृतिभावः इत्युक्ते किम्? नाम प्रकृतिभावः, प्रकृति इत्यस्य अर्थः भवति यथा अस्ति तथा स्वरूपं। तद् यथा पूर्वम् अस्ति तथैव अवशिष्यते, सन्धिकार्यं न भविष्यति, किमपि सन्धिकार्यं न भविष्यति इति तस्य अर्थः। अत्र मया वाक्यैः बोधितः प्रकृतिभावः इत्युक्ते पूर्वं ये सन्धिप्रकाराः उक्ताः, स्वरसन्धिप्रकारे ये स्वरसन्धिप्रकाराः पूर्वम् उक्ताः ते न भवन्ति इति अर्थः। प्रकृतिभावः भवति इत्यस्य अर्थः सन्धिकार्यं न। अग्रिमं वाक्यं मूलं नाम मूल यत् प्रकृतिपदं, यत् पदं यथा पूर्वम् अस्ति उदाहरणे तत् तथैव अवशिष्यते इति तस्य अर्थः। विशेषतया अयं सन्धि प्रकारः केवल अच संधि मध्ये नाम स्वर संधि मध्ये एव भवति। तत्रापि कुत्र विशेषतया यत्र यत्र गो शब्द पुनः आयाति, गो शब्देन सह प्राधान्येन अयं प्रकृतिभावः भवति इति तस्य अर्थः। किं किं विशिष्टम्? अयं संधि प्रकारः केवल अच संधि मध्ये नाम स्वर संधि मध्ये एव भवति। द्वितीयं यत्र यत्र गो शब्द आयाति, गो शब्द विषये अयं प्रकृतिभावः भवति प्राधान्येन। तस्य गो शब्दस्य कृते एव अग्रिमेषु सूत्रेषु अवङ् इति आदेशः विधीयते। सः अवङ् आदेशः अपि विशेषः वर्तते, तस्य विषये अहं यथा तस्य सूत्रं प्राप्नोति तदा बोधयामि। पुनः परिभाषासूत्रम् अस्माभिः पठितम्। अनियमे नियमकारिणी परिभाषा, इदं तु पठितम् आसीत्। इको यनचि यत्र सूत्रम् आसीत् तत्र मया बोधितम्। इको यनचि इकस्थाने यन् स्यात् इति उक्तम् आसीत्। नाम इकस्थाने यन् स्यात्, किन्तु यः आदेशरूपेण विधीयते सः कस्य स्थाने भवेत्? पूर्वस्य स्थाने अथवा पर? तत्कृत्वा तत्र एका परिभाषा आसीत्। क्रमेण तत्र परिभाषा अस्माभिः पठिताः। यत्र यत्र अनियमः भवति तत्र तत्र परिभाषासूत्रं नियमं कारयति। उदाहरणार्थं तत्र अलोन्त्यस्य इति एका परिभाषा आसीत्। अनचिच तु विधिसूत्रं। षष्ठी किं द्वितीयं सूत्रम् आसीत्। स्थानीन्तरतमः इति अपरा परिभाषा आसीत्। यत्र यत्र अस्तु, परिभाषासूत्रस्य स्वातन्त्र्येण प्रयोगः न भवति, किन्तु तस्य उपयोगः विधिसूत्रस्य कृते एव भवति। इको यनचि इति आदेशः विधीयते इको यनचि इति सूत्रेण, यण् इति आदेशः, किन्तु यनादेशे अपि स्थानी मध्ये कः आदेशः कर्तव्यः इति कृत्वा परिभाषासूत्रम् आयाति। स्थानीन्तरतमः, यदा सदृशतम स्थानम् अस्ति तत्र तत्र समान आदेशः कर्तव्यः, सदृश आदेशः कर्तव्यः इति बोधयति। अस्तु, अधुना एतत् सर्वं किमर्थम् अहं बोधयामि? पुनः अग्रिमे प्रकृतिभावे प्रकृतिभावप्रकरणे परिभाषासूत्राणि आगमिष्यन्ति, तेषां कृते इदं सर्वं बोधयामि। अस्तु, एतावता
आदेशः कुत्र कुत्र भवति, कथं भवति तद्विषये अस्माभिः ज्ञातम्। उदाहरणार्थं प्रथमं सूत्रमस्ति स्थानिन्तरतमः। स्थानिन्तरतमः सूत्रं किं वदति? आदेशः सदृशतमः स्यात् इति। स्थानं प्रयत्नं दृष्ट्वा आदेशः कर्तव्यः। यकारस्य स्थाने इको यनचि इत्यस्मिन् सूत्रे इकः स्थाने नाम इ उ ऋ लृ एतेषां स्थाने य व र ल एते आदेशाः विहिताः। इकारस्य स्थाने यकारः इत्येव कथं वक्तव्यम्? उ इत्यस्य स्थाने वकारः कथं वक्तव्यं? तस्य कृते इदं सूत्रं परिभाषासूत्रं साहाय्यं विदधाति, साहाय्यं करोति। स्थानान्तरतमः, अन्तरतमः यः भवति नाम स्थानं प्रयत्नं दृष्ट्वा यः अन्तरतमः सः आदेशः कर्तव्यः। नाम किम्? इकारस्य स्थाने यकार एव कर्तव्यः। तस्मात् तयोः स्थानं समानम् अस्ति इति कृत्वा। अस्तु, सः एकः प्रकारः। द्वितीयः प्रकारः अस्माभिः दृष्टः। यदि स्थानिनः तथा आदेशस्य संख्या समाना अस्ति चेत् तत्र किं कर्तव्यं? यथासंख्यमनुदेश्य समानाम्, यथासंख्यमनुदेशः समानाम्। यदि स्थानिनः तथा आदेशस्य संख्या समाना चेत् क्रमेण एकैकं क्रियन्ते इति तस्य अर्थः। स्थानान्तरतमः अपरं कार्यं करोति तथा यथासंख्यमनुदेशः समानम् अपरं कार्यं करोति। स्थानान्तरतमः किं? स्थानं दृष्ट्वा प्रयत्नं दृष्ट्वा कार्यं करोति, यथासंख्यमनुदेश्य संख्यां दृष्ट्वा। यदि स्थानिनः संख्या 4 अस्ति तथा आदेशस्यापि 4 इति संख्या भवति चेत् तत्र यथासंख्यमनुदेश्य समानम् इति परिभाषासूत्रं कार्यं करोति। अपरम् एकम् अस्माभिः टी भागः दृष्टः। टी भागः किं? सूत्रं किम् आसीत्? अचोन्त्यादि इति। अचां मध्ये नाम स्वराणां मध्ये स्वरेषु यः अन्तिमः स्वरः तस्य टी संज्ञा भवति। यत्र टी निर्दिष्टेन कार्यं क्रियते चेत् तत्र समस्या एव नास्ति। तस्य साक्षात् टी भागस्य स्थाने एव आदेशः क्रियते इति त्रयमपि अवगताः स्युः भवद्भिः। आदेशः कुत्र कर्तव्यः? प्रथमं स्थानान्तरतमः द्रष्टव्यः। यदि स्थानान्तरतमः कार्यं न करोति किन्तु स्थानिनः तथा आदेशस्य संख्या समाना तत्र यथासंख्यमनुदेश्य समानं कार्यं करोति। यत्र साक्षात् टी भागं मनसि निधाय यदि कार्यं क्रियते तत्र तु सरलमस्ति। साक्षात् सम्पूर्णस्य टी भागस्य स्थाने आदेशः भवति इति आदेशस्य त्रिधा गतिः अधुना उक्ता मया। अधुना अग्रे किन्तु आदेशः कुत्र कर्तव्यः इतोपि एकः प्रश्नः उदेति। यदि स्थानी एकाल् अस्ति, एक अल्, अल् इत्युक्ते एकः वर्णः, यदि स्थानी एक अल वाली अस्ति, एक वर्ण वाली यदि स्थानी है तो वह आदेश कहाँ करना है, ऐसा प्रश्न। तस्मिन् इको यनचि इत्यत्र अस्माभिः स्थानान्तरतमः यद्यपि इक् इत्यत्र इ इति स्थानम् अस्ति चेत् सः एक अल् अस्ति, एक एव वर्णः खलु। तत्र एक आल् स्थानी अस्ति चेत् एवं गति भवति। तत्र यकारः हलन्ते यकारस्य अतः क्षम्यताम्, तत् स्पष्टम् अधुनैव करिष्यामि। यकारः अन्यत्र तु अधुना पश्यन्तु। यदि स्थानी एक एव अल् वत् अस्ति चेत् तत्र आदेशः क्रियते स्थानान्तरतमः इत्यनेन। एकः पर्यायः। अपरः पर्यायः यचो यवा यावः इत्यत्रापि एक स्थाने वर्तते। एकारस्य स्थाने अय, ऐकारस्य स्थाने आय,
ओकारस्य स्थाने औ, औकारस्य स्थाने आव्, ए इति एकः एव एक अल् तत्र अस्ति, ऐकारे अपि एक एव अल् अस्ति, ओकारे अपि एक एव अल् चेत् तत्र स्थानान्तरतमः कर्तव्यः वा इति प्रश्नश्चेत् न। यथा संख्या यदि समाना अस्ति तत्र यथासंख्यमनुदेशसमानाम् इति परिभाषया कार्यं कर्तव्यम् इति तस्य अर्थः। तत्रापि किम् अय इति आदेशः भवति कुत्र, एक आल् प्रदेशे, एक अल् प्रदेशे, अत्रापि एक अल् वर्तते, अत्रापि एक अल् वर्तते, तत्र किं कर्तव्यम्, ऐदर् स्थानान्तरतमः कर्तव्यः अथवा यथासंख्यमनुदेशसमानां कर्तव्यः। तथा टी भागविषये अधुना अनचि च, अनचि इति यरो द्वे द्वित्वं विदधाति। द्वित्वं कुत्र, शुद्ध्युपास्य इति उदाहरणम् अस्माभिः पठितम् इको एनचि इत्यत्र। तत्र अनचि च इति सूत्रं मध्ये एव आपतितं विकल्पेन द्वित्वं तत्र कर्तव्यं चेत् विकल्पेन द्वित्वं कस्य स्थाने उच्यते, धकारस्य द्वित्वं। धकार इति एक अल् वर्तते, एक एव वर्णः वर्तते, नाम एते त्रयेपि त्रयाणि अपि उदाहरणानि कस्य, त्रीणि अपि उदाहरणानि कस्य कृते, क्षम्यतामः, त्रीणि अपि उदाहरणानि एक अल् स्थानिनः कृते वर्तन्ते। त्रिषु अपि एक एव स्थाने वर्तते, एक एव अल् वर्तते स्थानि मध्ये, इ इति एक वर्णः, ए इति एक वर्णः, ध इति एक वर्णः। अधुना उदाहरणानि तथा उपलभ्यन्ते यत्र स्थानि एक अल् नास्ति किन्तु अनेक अल् भवति। तत्र कथं व्यवस्था कर्तव्या तस्य कृते अधुना अग्रिमं किमपि बोधयामि। अग्रे अनेक आल् स्थानि अपि भवति, नाम एकस्मिन् प्रदेशे अनेके वर्णाः भविष्यन्ति, एकस्मिन् स्थाने अनेके वर्णाः भविष्यन्ति चेत् तत्र स्थानेनि संपूर्णस्य स्थाने मध्ये आदेशः कर्तव्यः उत अन्तिमे तत्र आदेशः कर्तव्यः उत आदिभागे, आदिमे भागे कर्तव्यः इति समस्या। पुनः पश्यन्तु, यदि स्थानि वर्तते, स्थानि मध्ये यदि बहुवर्णाः भवन्ति, अनेक अल् नाम किम्, अनेके वर्णाः भवन्ति। अधुना तत्र कश्चन एकः आदेशः कर्तव्यः चेत् सः आदेशः संपूर्णस्य स्थानि मध्ये भवति उत स्थानिनः आदिमे भागे भवति उत स्थानिनः अन्तिमे भागे भवति इति समस्या। एक अल् भवति चेत् तत्र तु अस्माभिः कार्यं कृतं। यदि एक अल् अस्ति, केवल स्थानि मध्ये एक अल् वर्तते, तत्र स्थानान्तरतमः अपि कार्यं करोति यदि तस्य तत्र अवकाशः वर्तते। यदि यथासंख्यमनुदेशः अस्ति, नाम आदेशस्य तथा स्थानिनः संख्या समाना चेत् तत्र तत् कार्यं करोति। यदि टी भागेन निर्दिष्टं कार्यमस्ति चेत् तत् कार्यं करोति। अधुना स्थानिनः संख्या तु दीर्घा वर्तते, बहु वर्तते चेत् प्रथमस्य स्थाने कर्तव्य आदेशः अथवा अन्तिमस्य अथवा सम्पूर्णस्य स्थाने इति प्रश्नः। एवं प्रश्ने सति किं कर्तव्यं तस्य व्यवस्थामहं प्रतिपादयामि। तत्र उदाहरणेन बोधयामि। अनङ् सौ इति उदाहरणं, सुप्रत्ययपरे सति अनङ् आदेशः भवति। अधुना सखी शब्दस्य कृते अनिङ् आदेशः विधीयते प्रथमा विभक्तेः सुप्रत्यये परे सति। अधुना पश्यन्तु, सखी इत्यत्र अनङ् इति आदेशः विधीयते। अनङ् आदेशेषु अपि अङ् अन् अवशिष्यते। संपूर्णस्य सखी स्थाने अन् आदेशः कर्तव्यः उत सखी शब्द इत्यत्र विद्यमानः यः इ तत्र कर्तव्यः अथवा सखी शब्दस्य आदिमे भागे कर्तव्यः इति प्रश्नः। अन् आदेशो तु भवति, स्थानि मध्ये स अस्ति, ख अस्ति, इ अस्ति, नाम अनेक आल् स्थानि वर्तते खलु। सखी इति संपूर्णस्य स्थाने अन् आदेशः विधीयते। सः अन् आदेशः सखी शब्दस्य आदिमे भागे भवति, अन्तिमे भागे भवति उत संपूर्णस्य स्थानिनः सखी शब्दस्य मध्ये भवति इति प्रश्नः। इति प्रश्नश्चेत् उच्यते
सम्पूर्णस्य सख् शब्दस्य स्थाने अनङ् आदेशः कर्तुं शक्यः इति प्रश्नः, उत आदिमे भागे कर्तुं शक्यः इति प्रश्नः, उत सम्पूर्ण अन्तिमभागस्य अनङ् आदेशः कर्तव्यः इति प्रश्नः। त्रयः प्रश्नाः। स्थानीय अस्ति अनिक अल वाला, उसके पहले भाग में करना है अनंग आदेश, उसके मध्य भाग में नाम संपूर्ण भाग में करना है, उत उसके अंतिम भाग में करना है। ये तीन शब्द ध्यान में रखिएगा। संपूर्ण स्थान में करना है या आदि स्थान में करना है या अंतिम स्थान में, ये प्रश्न है। अभी इसको सॉल्व करने वाले हम 2-3 सूत्रों से, ठीक है। समस्या ध्यान में आई तो उत्तर आ जाएगा, ठीक है। हमने अब तक क्या क्या देखा? अब तक हमने जितने भी सूत्र देखे ना, उन सब में क्या था? एक आल स्थानीय था, एक ही अल हमें मिलता था, है कि नहीं? किसी एक के स्थान पे ही हम आदेश करते थे। लेकिन अभी कुछ ऐसे आदेश हमें मिलेंगे जहां स्थानीय में बहुत सारे अल रहेंगे, नाम वर्ण रहेंगे। तो वहां क्या क्या समस्या आ सकती है? तो उस पूर्ण स्थानीय के पहले भाग में करना है, अंतिम भाग में करना है या संपूर्ण स्थान में, यही समस्या है। तो उसका उत्तर अभी इन 3 सूत्रों से, 3-4 सूत्रों से मिलेगा। तत्र सूत्रम अस्ति अलोन्त्यस्य, अस्माभिः एतत् सूत्रं पूर्वं पठितम् इको यनचि इत्यत्र। अलोन्त्यस्य इति एकं सूत्रं, ङिच्च इति अपरं सूत्रं क्रमेण अहं बोधयामि। 52, 53, 54 तथा पुनः आयाति 50, न तत्र किमपि चेञ्ज् कर्तव्यम्। अनेकाल्चित् सर्वस्य एतत् सूत्रसङ्ख्यां पुनः द्रक्ष्यामि। निमिषमेकम्, अधुनैव पश्यामि। अनेकाल्चित् 55 should be. अस्तु, अधुना एते चत्वारि अपि आदेशस्य स्थाननिर्देशं कुर्वन्ति। आदिमे भागे भवेत्, उत अन्ते भवेत्, अथवा सम्पूर्णस्य स्थाने। एते सूत्राणि क्रमेण अस्माभिः प्रकृतिभावप्रकरणे पठिष्यन्ते चेत् समस्या नास्ति। अधुना पश्यन्तु, अनेक अल् स्थानिनी आदेशः कुत्र कर्तव्यः? यदि स्थानी अनेक अल् वाली अस्ति तो उसमें आदेश कहाँ करना है, ऐसा प्रश्न। चेत उसके लिए बोलते हैं, यदि अनेक अल् भी होती है लेकिन टी भागस्य उसका निर्देश किया है तो संपूर्णस्य स्थाने एव भवति इति प्रथम तत्र समस्याः परिहारः जातः। यदि स्थानी बहुत अल वाली है, नाम बहुत वर्ण वाली है, लेकिन उसमें भी टी भाग से कई आदेश का विधान किया है ना, तो आदेश संपूर्ण स्थान में हो जाएगा, टी भाग में हो जाएगा। अधुना यदि टी भागः नास्ति चेत् किं कर्तव्यं? चेत् अग्रिमं सूत्रमस्ति, अनेक अल् षित् सर्वस्य संपूर्णस्य स्थाने आदेशः कर्तुं शक्यते। केन सूत्रेण? अनेक अल् षित् सर्वस्य इति एकं सूत्रं, तस्य अहम् अग्रिमे स्लैड् मध्ये तस्य उल्लेखः करिष्यामि। अथवा अन्तिमवर्णस्य भागे आदेशः कर्तव्यः केन सूत्रेण? ङिच्च इति सूत्रेण सर्वदा अन्तिमवर्णस्य स्थाने आदेशः भवति। आदिवर्णस्य स्थाने केन सूत्रेण आदेशः भवति इति चेत् आदेः परस्य। त्रीणि सूत्राणि महत्वपूर्णानि। अनेक अल् षित् सर्वस्य इति सूत्रं किं कार्यं करोति? संपूर्णस्य स्थानिनः स्थाने आदेशः करोति, संपूर्णस्य। ङिच्च इति सूत्रं किं करोति? स्थानिनः अन्तिमः यः वर्णः तस्य अन्तिमवर्णस्य स्थाने आदेशः करोति। आदेः परस्य सूत्रं किं करोति? स्थानिनः आदिवर्णस्य स्थाने आदेशः करोति इति तस्य अर्थः। अधुना एकम् एकं सूत्रं पठिष्यामः। अलोन्त्यस्य इति प्रथमं सूत्रं, तस्य अर्थः कः? षष्ठी निर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इति। उदाहरणं किम्? उदाहरणम् उक्तमासीत् संयोगान्तस्य लोपः। एतत् सर्वम् अस्माभिः
तत्र यनादेशप्रकरणे पठितं। यदि भवन्तः स्मरन्ति चेत् अधुना अवगमनं तु भविष्यति। संयोग अन्तस्य लोपः, संयोगः हलोनन्तरा संयोगः, यत्र संयोगः वर्तते संयुक्तवर्णाः भवन्ति तस्य अन्तिमः यः वर्णः तस्य लोपः भवेत् इति अनेन सूत्रेण बोध्यते। सु ध ध य उपास्य इति स्थितिः आसीत्, तत्र ध ध य इत्यत्र संयोगः वर्तते वर्णानां, तत्रापि सु ध ध य इत्यत्र यकारः अन्तिमः वर्णः चेत् संयोग अन्तस्य वर्णस्य लोपः भवति। केन सूत्रेण? संयोगान्तस्य लोपः। चेत् यकारस्य लोपः प्राप्तः आसीत्, तर्हि सः लोपः केन आधारेण क्रियते इति चेत् अलोन्त्यस्य। यदि षष्ठी निर्दिष्टः, यदि अन्त्यस्य अलः आदेशः विधीयते तत्तु अन्त्यस्य एव स्थाने भवेत् इति तस्य अर्थः। इति कृत्वा यकारस्य एव स्थाने सः आदेशः विधीयते। अस्तु, किन्तु तस्यापि वार्तिककारेण निषेधः कृतः आसीत्। यणः प्रतिषेधो वाच्यः इति कृत्वा शुद्ध्युपास्य रूपं तत्र सिद्ध्यति। किन्तु अत्र अवगमनम् एवमेव स्यात्, यदि सूत्रार्थे षष्ठी निर्दिष्टः कश्चन आदेशः अस्ति, षष्ठी विभक्त्या कश्चन आदेशः निर्दिश्यते चेत् सः अन्त्यस्य एव स्थाने भवेत् इति अर्थः। अलोन्त्यस्य इति सूत्रं किं वदति? यदि षष्ठी विभक्ति के द्वारा यदि कोई आदेश विधीय है, विहित है, तो वो केवल अंतिम वर्ण से स्थाने कर्तव्य है, तो अंत्य वर्ण के स्थान में हो जाए, इतना ही इसका अर्थ है। ठीक है, उदाहरण यहाँ बताया था, सुदधय इत्यत्र यकारस्य स्थाने लोपः भवति। अन्यदेकम् उदाहरणम् अस्माभिः न पठितं किन्तु बोधयामि। तत् शब्दस्य स्थाने अकारः आदेशः भवति, विभक्ति प्रत्यये परे सति चेत् तद् प्लस् औ इति द्विवचनस्य प्रत्ययः आसीत्। औ इति विभक्ति तस्य संज्ञा भवति, सः विभक्तौ परे सति नाम विभक्ति प्रत्यया परे सति तत् इति शब्दस्य स्थाने अकारादेशो कर्तव्यः इति तस्य अर्थः। किन्तु तत्रापि आदिमस्थाने भवेत्, अन्ते भवेत्, उत सम्पूर्णस्य स्थाने इति चेत् यदि तत्र सूत्रेण षष्ठी विभक्ति निर्दिष्टा अस्ति चेत् सः अन्त्यस्य स्थाने भवेत् इति तस्य अर्थः। इति कृत्वा तद् इत्यत्र अन्तिमः वर्णः कः? द। तस्य दकारस्य स्थाने अकार आदेशः कर्तव्यः। केन आधारेण? अनेन अलोन्त्यस्य, अन्त्यस्य एव अलः आदेशः भवेत् इति अर्थः। अन्त्यस्य अलः अयम् अकारादेशो भवति। अधुना पुनः एकं सूत्रं, तत्र दिव् इति एकः शब्दः, तस्य स्थाने औकारादेशो भवति। दिव् प्लस् सु प्रत्ययः, तत्रापि आदेशः कर्तव्यः, किन्तु आदिमे भागे कर्तव्यः उत अन्तिमे भागे उत सम्पूर्णस्य इति चेत् अलोन्त्यस्य इति सूत्रं तत्र आगच्छति। तत् सूत्रं वदति, यदि षष्ठी निर्दिष्टेन किमपि कार्यं क्रियते, दिवशब्दस्य षष्ठी विभक्ति अस्ति चेत् तस्य कस्य वर्णस्य स्थाने भवेत्? अन्तिमवर्णस्य स्थाने आदेशः भवेत्। अधुना दिव् इत्यत्र अन्तिमः वर्णः वकारः, तस्य स्थाने औकार आदेशो भवति इति अर्थः। एतद् अवगतम् अलोन्त्यस्य। जहाँ जहाँ षष्ठी विभक्ति से कुछ कार्य विहित है ना, वो अंतिम वर्ण के स्थान पे हो जाए। अस्तु, अधुना अस्यापि सूत्रस्य अपवादत्वेन अग्रिमा परिभाषा आयाति। अलोन्त्यस्य इति अपि परिभाषासूत्रं, परिभाषासूत्रस्यापि अपवादात्मकी अपरा परिभाषा भवति। अधुना आदे परस्य इति अपरा परिभाषा। अपरा आदेः परस्य अनेन परस्य कार्यम् उच्यते चेत् आदेः एव भवेत् इति अस्य अर्थः। अत्रापि चेत् इति अलन्त्यं भवेत्, न तु अन्त्यस्य। नाम किं? पुनः पश्यन्तु। आदेः परस्य इति परिभाषा अग्रिमे स्लाइड् मध्ये दर्शयामि।
आदेः परस्य अनेन परस्य कार्यम् उच्यते। अनया परिभाषया अनेन सूत्रेण परस्य कृते कार्यम् उच्यते चेत् तत् आदेः एव भवेत् न तु अन्तस्य इति। उदाहरणं किं? द्वि प्लस् अपः इत्यत्र द्वि तत्कृते बोधयामि। द्विपः तत्पूर्वम् आदेः इति सूत्रस्य अर्थं बोधयामः। आदेः परस्य परस्य यद् विहितं तत् तस्य आदेः बोध्यम्। यदि परस्य कृते कार्यं विहितम् अस्ति परशब्दस्य कृते चेत् तस्य आदिमवर्णस्य स्थाने कार्यं कर्तव्यम् इति अर्थः। अनेन किम् अभूत्? अलोन्त्यस्य इत्यस्य अपवादात्मकम् इदं सूत्रम् अभूत्। अलोन्त्यस्य यद्यपि षष्ठीविभक्त्या विहितम् अस्ति किन्तु तत् आदेः कृते बोधितं नासीत्। यदि कार्यम् आदेः कृते बोध्यते चेत् आदिमवर्णस्य क्षम्यतां परस्य कृते कार्यं विधीयते चेत् तत् कार्यम् आदेः भवेत् इति अर्थः। उदाहरणं किं? द्विशब्दात् परस्य अपः इकारादेशो भवेत् इति उच्यते। द्वि इति शब्दः वर्तते। द्विशब्दात् परः यः अप् शब्दः तस्य इकारादेशो भवति। अधुना पश्यन्तु, परस्य यद् विहितम्, अत्र परः वर्णः कः? अप् इति परः खलु। परः अप् इति वर्णः। परस्य यद् विहितं, परस्य कृते कः आदेशः विहितः? इकारादेशः। सः तस्य आदेः वर्णस्य स्थाने भवेत्। अधुना अप् इति सम्पूर्णः शब्दः, किन्तु तत्रापि सः सम्पूर्णस्य स्थानिनः न भवेत्, तस्य आदिमे वर्णे भवेत् इति अर्थः। तत्कृत्वा किं भवति? द्वि अधिक इ अधिक प द्वीप इति शब्दः अनेन साध्यते। एतत् सूत्रम् अवगतं? सूत्रार्थं पुनः अस्य उपयोगः भविष्यति, तत्र अहं बोधयामि। पुनः हिंदी भाषया वदामि। जो आदेश अग्रिम वाले शब्द के लिए विहित है, पर मतलब आगे वाला, तो वो आदेश आगे के स्थान पे होगा। आगे के भी स्थान में जो प्रथम वर्ण है ना, उसके स्थान पे होगा, ऐसा उसका अर्थ है। पर के लिए जो भी आदेश विधान किया है वो आदेश उसके आदिम वर्ण के स्थान पे होगा, ऐसा अर्थ। उदाहरण, ज शब्दात् परस्य इयस् इत्यस्य आकारादेशो भवति। ज ऐसा एक शब्द है, उसके आगे है इयस्, तो इयस् शब्द के लिए जो भी आदेश कहा जाएगा आकारादेश, वो उसके प्रथम वर्ण के स्थान पे होगा। उदाहरण किम? ज प्लस इयस। इयस शब्द के लिए उन्होंने आदेश कहा गया है, कौन सा आदेश? आकार आदेश। वो आकार आदेश कहाँ होगा? संपूर्ण इयस स्थान पे होगा, अंत्य स्थान पे होगा, या प्रथम स्थान पे? वो बोलते हैं आदेः परस्य इति सूत्रेण किं बोध्यते? यदि परस्य कृते आदेशः विहितः अस्ति चेत् सः प्रथमवर्णस्य स्थाने अथवा आदेः भवेत् इति अर्थः। तेन किं भवति? ज प्लस आ, तत्र आ इति आदेशः आयाति। जायस् इति शब्दः, जायांसि जायस् इति शब्दः अनेन भवति, जो बड़ा है उसका अर्थ। पुनः एकम् उदाहरणं, दिव इति शब्दस्य कृते औकारादेशो भवति चेत् तत्र 10 निमेषाः अवशिष्टाः। अधुना दिवशब्दस्य स्थाने औकारादेशो अत्र मया अन्यद् अपि स्थापितम्। एतत् त्यजन्तु, एतत् द्वयम् अवगच्छन्तु, एतत् अहम् अनन्तरं दक्षामि। एतत् अवगतं चेत् उचितम्। अग्रे सरामि। अधुना किं किं दृष्टम्? अलोन्त्यस्य आदेः परस्य इति परिभाषासूत्रम्, अलोन्त्यस्य इत्यपि परिभाषासूत्रम्। अधुना आदेः परस्य इत्यस्य अपि अपवादात्मकी अपरा परिभाषा
अनेकाल्चित् सर्वस्य इति परिभाषा। अधुना तां पुनः अत्र स्थापयामि। अनेकाल्चित् सर्वस्य, अनेक अल् यः आदेशः अथवा यः षित् आदेशः भवति स सम्पूर्णस्य स्थानिनः भवति इति एतस्य अर्थः। पश्यन्तु, इदम् इति एकः शब्दः, तस्य शब्दस्य स्थाने इष् इति आदेशः विधीयते। अधुना इष् इति आदेशमध्ये अधुना आदेशे अपि अनेक आलत्वम् अस्ति, अनेक अल्त्वम् अस्ति। एतावता कुत्रचित् एक एव अल् भवति स्म स्थानिमध्ये। अत्र तु स्थानिमध्ये अनेक अल् अस्ति। अनेक अल् नाम अनेके वर्णाः भवन्ति, न एक इति अनेक। अत्र इ अपि एक वर्तते, श अपि वर्तते, नाम अनेक अल् वर्तते। अनेक अल् अस्ति इति चेत् कुत्र कर्तव्यः इति प्रश्नः। हाँ, अधुना किम् उच्यते? अनेक अल् षित् सर्वस्य। यदि अनेक अल् अस्ति तत्रापि षित् वर्तते। षित् नाम किम्? यदि आदेशे शकारः अस्ति, शकारस्य इत् संज्ञा अस्ति, सः इत् संज्ञा किम् उच्यते? षित् इति उच्यते। शकारस्य इत् संज्ञा षित् इति नाम्ना ज्ञायते। यदि आदेशः षित् अस्ति, नाम आदेशमध्ये यदि शकारस्य इत् संज्ञा अस्ति चेत् तादृशः आदेशः संपूर्णस्य स्थानिनः भवति। यदि आदेश में शकार की इत् संज्ञा हो गई है, वैसा वाला आदेश संपूर्ण स्थानी में होगा। उदाहरणं किम्? इदं प्लस तः। एतस्याम् अवस्थायाम् इदं शब्दस्य कृते आदेशः विधीयते, इष् इति आदेशः। सः इष् आदेशः तत्र शकारस्य इत् संज्ञा भवति, तस्य लोपः इति सूत्रेण तस्य लोपः अपि भवति, केवल इ अवशिष्यते। चेत् यः शकारः किमर्थं स्थापितम् इति प्रश्नः भवति। तस्य शकारस्य प्रयोजनम् अस्ति, यदि आदेशे शकारः अस्ति, तस्य यदि इत् संज्ञा अस्ति चेत् तस्य षित् आदेशः इति उच्यते। यत्र यत्र षित् आदेशः भवति, सः षित् आदेशः सम्पूर्णस्य स्थानिनः भवति इति अर्थः। अधुना सम्पूर्णस्य इदम् इति स्थानिनः स्थाने केवल इ इति आदेशः भवति, तेन इतः इति रूपं भवति। तथैव अष्टन् इति शब्दः, तस्मात् परे जस् यः प्रत्यय आयाति, सु औजस् इति बहुवचनस्य प्रत्ययः, तस्य जसः स्थाने औष् इति आदेशः भवेत्। अधुना पश्यन्तु, अष्टन् प्लस अस्, जस् इत्यत्र जकारस्य इत् संज्ञा भवति, अकार अवशिष्यते। अधुना पश्यन्तु, अष्टन् प्लस अस् इति अस्ति। अत्र अष्टन् इति शब्दस्य कृते यः परे विद्यमानः जस्, तस्य कृते औष् इति आदेशः विधीयते। सः संपूर्णस्य स्थाने भविष्यति। कस्मात्? यतो हि औष् इत्यत्र शकारः अस्ति, शकारस्य इत् संज्ञा अस्ति, सः इत् संज्ञक अस्ति इति कृत्वा षित् इति नाम्ना ज्ञायते। यदि आदेशः षित् अस्ति चेत् सः संपूर्णस्य स्थानिनः भवेत् इति तस्य अर्थः। अस् इति स्थानी आसीत्, तस्य संपूर्णस्य स्थानिनः स्थाने औ इति आदेशः भवति, संपूर्णस्य इति तस्य अर्थः। एतावता स्पष्टम्? हेलो? स्पष्टम्। अस्तु, इतोपि अधुना यत्र इष् इति अपि शकारान् षित् आदेशः आसीत्, औष् इति अपि षित् आसीत् इति कृत्वा षित् आदेशः सर्वादेशो भवति, सम्पूर्णस्य स्थाने भवति इति अर्थः। अधुना पुनः इदम् अन्तिमं सूत्रम्। अधुना ङिच्च। ङिच्च किं वदति? ङित् अनेक आल् अपि अन्त्यस्य एव भवति। यदि आदेशे ङ इति वर्णः आयाति आदेशे, चेत् सः अन्त्यस्य स्थानिनः अन्ते मे भागे भवति इति अर्थः। उदाहरणं किं? सखी इति शब्दः अस्ति, सखी शब्दस्य कृते अनङ् इति आदेशः विधीयते। सः आदेशः कीदृशः अस्ति? ङित् अस्ति। नाम किं? तत्र गकारस्य इत् संज्ञा अस्ति इति कृत्वा तस्य ङित् वर्तते। अधुना कुत्र कर्तव्यः सः?
सम्पूर्णस्य भवेत् उत आदिमवर्णे भवेत् उत अन्तिमे वर्णे इति चेत् ङिच् इति सूत्रं किं वदति? ङिच् सूत्रं वदति यदि आदेशे ङित् वर्तते, अनङ् इति आदेशः अस्ति, तत्र ङ इत्यस्य इत् संज्ञा अस्ति इति कृत्वा सः ङित् अस्ति। यदि आदेशः ङित् अस्ति चेत् सः कुत्र कर्तव्यः? उच्यते अन्त्यस्य एव स्यात्, सः आदेशः अन्त्यस्य एव भवेत् इति कृत्वा सखि इत्यत्र केवल इकारस्य स्थाने अन् इति आदेशो भवति। तेन सख् अन् स इति अवशिष्यते। पुनः सखा इति शब्द अनेन साध्यते। अन्तिमे सकारस्य इत् संज्ञा भवति, नकारस्य लोपो भवति। तत्सर्वं कृत्वा सखा उपधा इत्यस्य दीर्घः भवति, सखा इति रूपं साध्यते। तत् वयं पश्यामः सुबन्तप्रकरणे। मातृ इति शब्दः अपरम् उदाहरणं। मातृशब्दस्य आनङ् इति आदेशो भवति। उदाहरणं मात् अधिक ऋ प्लस् पितृ पितरौ, तत्र किम् आनङ् आदेशो भवति। कुत्र? ऋकारस्य स्थाने। कस्मात्? आदेशे ङकारः अस्ति, सः ङित् इति नाम्ना ज्ञायते। यदि आदेशः ङित् आदेशः अस्ति चेत् सः आदेशः अन्तिमे वर्णे भवेत्, स्थानिनः अन्तिमे भागे भवेत् इति कृत्वा तृ इत्यत्र आन् भवति, मात् आन् इति। तत्रापि पश्यामः। एतत् तु अत्र नावगतमः, एतत् न भवेत्, क्षम्यताम्। एतत् अत्र ङित् इति वक्तव्यं वस्तुतः। अहम् अत्र एतद् निष्कासयामि, अपरं बोधयिष्यामि। अधुना संक्षिप्तया बोधयामि, निमेषद्वयमस्ति। अलोन्त्यस्य इति सामान्यसूत्रं सर्वत्रपि प्रवर्तते। तस्यापि अपवादात्मकम् आदेः परस्य इति सूत्रम्। यदि आदेशः परस्य कृते विहितः अस्ति चेत् तत्र आदिमे भागे भवेत् इति अर्थः। अस्य अलोन्त्यस्य तथा आदेशपरस्य इत्यस्यापि अपवादात्मकं सूत्रम् अस्ति। अनेक अल् चित् सर्वस्य। यदि आदेशः अनेक अल् वाला अस्ति अथवा आदेशमध्ये यदि षित् अस्ति, शकारस्य इत् संज्ञा अस्ति, शकारस्य इत् संज्ञा कश्चन वर्णः आदेशे अस्ति चेत् सः सम्पूर्णस्य स्थानिनः भवेत् इति एकः अर्थः। अस्यापि अपवादात्मकं ङिच् इति सूत्रम्। यदि आदेशः अनेक अल् वाला अस्ति लेकिन उसमें भी यदि ङ ऐसे निर्देश आता है ङ वर्ण का, जैसे कि अनङ् आदेश, आनङ् आदेश, तो उसमें क्या होगा? वो आदेश अंतिमे भाग में होगा, ऐसा अर्थ। पुनः बोधयामि एतस्मिन् विषये। अधुना आदेश कर्तव्य सति अनेक अल के जगह पे यदि आदेश करना है तो उसमें सर्वप्रथम आपको क्या क्या देखना है? आदेश वो ङित् वाला है या षित् वाला है। जब जब आदेश का निर्देश किया जाएगा उस आदेश में ङित् संज्ञा है या षित् है, वो देखना है। यदि ङित् अस्ति चेत् ङिच् इत्यनेन अन्तादेशः, षित् अस्ति इत्यनेन अनेकाल् सर्वस्य इत्यनेन सर्वादेशः। एतद् द्रष्टव्यं। ङित् अस्ति चेत् प्रथमं सूत्रं, षित् अस्ति चेत् अनेकाल् सर्वं। ततः नास्ति चेत् आदेशः एकाल अस्ति उत अनेकाल अस्ति, तद् द्रष्टव्यम्। अनेकाल अस्ति चेत् अनेकाल् सर्वस्य, एकाल अस्ति चेत् किम्? अग्रिम परस्य आदेशः अस्ति वा इति द्रष्टव्यम्। परस्य अस्ति चेत् किं कर्तव्यम्? आदेः परस्य इत्यनेन आद्यादेशः। यदि नास्ति, परस्य कृते विहितः नास्ति चेत् अलोन्त्यस्य इति क्रमेण अवगच्छन्तु। एतत् पुनः